श्रीशिवस्तोत्रम् असित उवाच। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्रः गुरूणां गुरुवे नमः। मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तुते। कालरूपः कल्यतां कालकालेश कारण कालादतीत कालस्त कालकाल नमोऽस्तुते। गुणातीत गुणाधार गुणबीज गुणात्मक गुणी सगुणिनां बीज गुणीनां गुरुवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावन तत्परः ब्रह्मबीज स्वरूपेण ब्रह्मबीज नमोऽस्तुते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थो मुनीश्वरः दीनवत्साश्रुनेत्रस्य पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वैश्वलं पुत्रं ज्ञानिनं चिरजीविनं भवेदनाढ्यो दुःखी च मूको भवति पंडितः। अभार्यो लभते भार्यां सुशीलां च पवित्रताम् इह लोके सुखं भूत्वा यातयन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्रः गुरूणां गुरुवे नमः। मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तुते। कालरूपः कल्यतां कालकालेश कारण कालादतीत कालस्त कालकाल नमोऽस्तुते। गुणातीत गुणाधार गुणबीज गुणात्मक गुणी सगुणिनां बीज गुणीनां गुरुवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावन तत्परः ब्रह्मबीज स्वरूपेण ब्रह्मबीज नमोऽस्तुते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थो मुनीश्वरः दीनवत्साश्रुनेत्रस्य पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः। स लभेद्वैश्वलं पुत्रं ज्ञानिनं चिरजीविनं भवेदनाढ्यो दुःखी च मूको भवति पंडितः। अभार्यो लभते भार्यां सुशीलां च पवित्रताम् इह लोके सुखं भूत्वा यातयन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्रः गुरूणां गुरुवे नमः। मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तुते। कालरूपः कल्यतां कालकालेश कारण कालादतीत कालस्त कालकाल नमोऽस्तुते। गुणातीत गुणाधार गुणबीज गुणात्मक गुणी सगुणिनां बीज गुणीनां गुरुवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावन तत्परः ब्रह्मबीज स्वरूपेण ब्रह्मबीज नमोऽस्तुते।
इति स्तुत्वा शिवं नत्वा पुरस्तस्थो मुनीश्वरः दीनवत्साश्रुनेत्रस्य पुलकाञ्चितविग्रहः असितेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद्वैश्वलं पुत्रं ज्ञानिनं चिरजीविनं भवेदनाढ्यो दुःखी च मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पवित्रताम् इह लोके सुखं भूत्वा यातयन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम् जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्रः गुरूणां गुरुवे नमः मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तुते कालरूपः कल्यतां कालकालेश कारण कालादतीत कालस्त कालकाल नमोऽस्तुते गुणातीत गुणाधार गुणबीज गुणात्मक गुणी सगुणिनां बीज गुणीनां गुरुवे नमः ब्रह्म स्वरूप ब्रह्मज्ञ ब्रह्म भावन तत्परः ब्रह्म बीज स्वरूपेण ब्रह्म बीज नमोस्तुते इति स्तुत्वा शिवं नत्वा पुरस्तस्थो मुनीश्वरः दीनवत्साश्रुनेत्रस्य पुलकाञ्चितविग्रहः असितेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद्वैश्वलं पुत्रं ज्ञानिनं चिरजीविनं भवेदनाढ्यो दुःखी च मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पवित्रताम् इह लोके सुखं भूत्वा यातयन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम् जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्रः गुरूणां गुरुवे नमः मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तुते कालरूपः कल्यतां कालकालेश कारण कालादतीत कालस्त कालकाल नमोऽस्तुते गुणातीत गुणाधार गुणबीज गुणात्मक गुणी सगुणिनां बीज गुणीनां गुरुवे नमः ब्रह्म स्वरूप ब्रह्मज्ञ ब्रह्म भावन तत्परः ब्रह्म बीज स्वरूपेण ब्रह्म बीज नमोस्तुते इति स्तुत्वा शिवं नत्वा पुरस्तस्थो मुनीश्वरः दीनवत्साश्रुनेत्रस्य पुलकाञ्चितविग्रहः असितेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद्वैश्वलं पुत्रं ज्ञानिनं चिरजीविनं भवेदनाढ्यो दुःखी च मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पवित्रताम् इह लोके सुखं भूत्वा यातयन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम् जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च
योगीन्द्राणां च योगीन्द्रः गुरूणां गुरुवे नमः। मृत्यो मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कल्यतां कालकालेश कारण कालादतीत कालस्त कालकाल नमोऽस्तु ते। गुणातीत गुणाधार गुणबीज गुणात्मक गुणी सगुणिनां बीज गुणीनां गुरुवे नमः। ब्रह्म स्वरूप ब्रह्मज्ञ ब्रह्म भावन तत्परः ब्रह्म बीज स्वरूपेण ब्रह्म बीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थो मुनीश्वरः दीनवत्साश्रुनेत्रस्य पुलकाञ्चितविग्रहः असितेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद्वैश्वलं पुत्रं ज्ञानिनं चिरजीविनं भवेदनाढ्यो दुःखी च मूको भवति पंडितः अभार्यो लभते भार्यां सुशीलां च पवित्रताम् इह लोके सुखं भूत्वा यातयन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्रः गुरूणां गुरुवे नमः। मृत्यो मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कल्यतां कालकालेश कारण कालादतीत कालस्त कालकाल नमोऽस्तु ते। गुणातीत गुणाधार गुणबीज गुणात्मक गुणी सगुणिनां बीज गुणीनां गुरुवे नमः। ब्रह्म स्वरूप ब्रह्मज्ञ ब्रह्म भावन तत्परः ब्रह्म बीज स्वरूपेण ब्रह्म बीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थो मुनीश्वरः दीनवत्साश्रुनेत्रस्य पुलकाञ्चितविग्रहः असितेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद्वैश्वलं पुत्रं ज्ञानिनं चिरजीविनं भवेदनाढ्यो दुःखी च मूको भवति पंडितः अभार्यो लभते भार्यां सुशीलां च पवित्रताम् इह लोके सुखं भूत्वा यातयन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम्। जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्रः गुरूणां गुरुवे नमः। मृत्यो मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपः कल्यतां कालकालेश कारण कालादतीत कालस्त कालकाल नमोऽस्तु ते। गुणातीत गुणाधार गुणबीज गुणात्मक गुणी सगुणिनां बीज गुणीनां गुरुवे नमः। ब्रह्म स्वरूप ब्रह्मज्ञ ब्रह्म भावन तत्परः ब्रह्म बीज स्वरूपेण ब्रह्म बीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थो मुनीश्वरः दीनवत्साश्रुनेत्रस्य पुलकाञ्चितविग्रहः
असि तेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद्वैश्वलं पुत्रं ज्ञानिनं चिरजीविनं भवेद्दनाढ्यो दुःखी च मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पवित्रताम् इह लोके सुखं भूत्वा यातयन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम् जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्रः गुरूणां गुरुवे नमः मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तुते कालरूपः कल्यतां कालकालेश कारण कालादतीत कालस्त काल नमोऽस्तुते गुणातीत गुणाधार गुण बीज गुणात्मक गुणी सगुणिनां बीज गुणीनां गुरुवे नमः ब्रह्म स्वरूप ब्रह्मज्ञ ब्रह्म भावन तत्परः ब्रह्म बीज स्वरूपेण ब्रह्म बीज नमोऽस्तुते इति स्तुत्वा शिवं नत्वा पुरस्तस्थो मुनीश्वरः दीनवत्साश्रुनेत्रस्य पुलकाञ्चितविग्रहः असि तेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद्वैश्वलं पुत्रं ज्ञानिनं चिरजीविनं भवेद्दनाढ्यो दुःखी च मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पवित्रताम् इह लोके सुखं भूत्वा यातयन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम् जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्रः गुरूणां गुरुवे नमः मृत्युस्वरूपेण मृत्युसंसारखण्डन मृत्योरीश मृत्युबीज मृत्युञ्जय नमोऽस्तुते कालरूपः कल्यतां कालकालेश कारण कालादतीत कालस्त काल नमोऽस्तुते गुणातीत गुणाधार गुण बीज गुणात्मक गुणी सगुणिनां बीज गुणीनां गुरुवे नमः ब्रह्म स्वरूप ब्रह्मज्ञ ब्रह्म भावन तत्परः ब्रह्म बीज स्वरूपेण ब्रह्म बीज नमोऽस्तुते इति स्तुत्वा शिवं नत्वा पुरस्तस्थो मुनीश्वरः दीनवत्साश्रुनेत्रस्य पुलकाञ्चितविग्रहः असि तेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद्वैश्वलं पुत्रं ज्ञानिनं चिरजीविनं भवेद्दनाढ्यो दुःखी च मूको भवति पण्डितः अभार्यो लभते भार्यां सुशीलां च पवित्रताम् इह लोके सुखं भूत्वा यातयन्ते शिवसन्निधिम् इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम् जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्रः गुरूणां गुरुवे नमः मृत्युस्वरूपेण मृत्युसंसारखण्डन
मृत्योरीश मृत्युबीज मृत्युंजय नमोस्तु ते। कालरूपः कल्यतां काल कालेश कारण कालादतीत कालस्त काल काल नमोस्तु ते। गुणातीत गुणाधार गुण बीज गुणात्मक गुणी सगुणिनां बीज गुणीनां गुरुवे नमः। ब्रह्म स्वरूप ब्रह्मज्ञ ब्रह्म भावन तत्परः ब्रह्म बीज स्वरूपेण ब्रह्म बीज नमोस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थो मुनीश्वरः दीनवत्साश्रुनेत्रस्य पुलकाञ्चितविग्रहः असितेन कृतं स्तोत्रं भक्तियुक्तस्य यः पठेत् वर्षमेकं हविष्यासि शङ्करस्य महात्मनः स लभेद्वैश्वलं पुत्रं ज्ञानिनं चिरजीविनं। भवेदनाढ्यो दुःखी च मूको भवति पंडितः अभार्यो लभते भार्यां सुशीलां च पवित्रताम् इह लोके सुखं भूत्वा यातयन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय सीताय दत्तमुत्तमम्। इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे अस्य कृतं शिवस्तोत्रं सम्पूर्णम्।